बाजा। ओम सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणि नमोऽस्तुते। मांगल्यगौर्यै नमः। नीराजनं दर्शयामि, सर्वोपचारान् समर्पयामि। मंगलगौरी माता की जय, माता की जय। కింద పెట్టేసేసి మాలలు మాలలు शुभकेशर आरोह शोभयन्ति मुखं मम मुखगुं हिमम शोभय भूयागुं सञ्च भगं कुरु यामाहरज्जपदग्ध श्रद्धायै कामायान्यै इमां तामपि न केहं भगेन सह वर्चसा, भगेन सह वर्चसा। विराजञ्जाभिष्टेर्यासरो गृहे लक्ष्मीराष्ट्रया मुखे तया मा सगुं सृजामसि। यावां पुष्पं वेद पुष्पान् प्रजावान् पुष्पवान् भवति चन्द्रभावां पुष्पमो पुष्पवान् प्रजावान् पुष्पवान् भवति। మాకు కూడా కాస్త ఇస్తే మాంగళ్యం వస్తుంది. అందరూ ఆ మాంగళ్యాలను చూసుకొని చక్కగా నమస్కారం చేసుకోండి. ఓం సర్వమంగళ మాంగళ్యే శివే సర్వార్థసాధికే దేవి నారాయణి శోభయంతి ముఖం మమ ముఖగం హిమశోభయ భూయాగం జమదగ్ని శ్రద్ధాయై కామాయాని।